पुनरेकवारं भवतां सर्वेषां संस्कृत ईपीजी पाठशालायां स्वागतमस्ति। वाक्य संरचना अहं यदुवीरस्वरूपशास्त्री राष्ट्रीय संस्कृत संस्थानस्य लखनऊ परिसरे व्याकरण विभागे अध्यापकोऽस्मि। अत्र भवतां पुरतः वाक्य संरचना सिद्धांत विषये चतुर्थ अध्यायः प्रस्तूयमानः वर्तते। अस्मिन् अध्याये भवन्तः दशलकाराणां विषये ज्ञास्यन्ति। अर्थात वाक्य निर्माण समये लकाराणां महती उपयोगिता अस्ति। यावत्पर्यन्तं लकाराणां ज्ञानं न भवति तावत्पर्यन्तं वाक्य निर्माणं वयं कर्तुं न प्रभवामः। अतः लकाराः कति भवन्ति, अमीषां सर्वेषामपि लकाराणां प्रयोगः कथं क्रियते, कदा क्रियते इत्यादि विषये भवन्तः अस्मिन् अध्याये अर्थात चतुर्थे अध्याये ज्ञास्यन्ति। तत्र पूर्वस्मिन् पाठे मया प्रतिपादितं यत् लकाराः 10 भवन्ति, किन्तु तत्र इदं न प्रतिपादितं तेषां लकाराणां प्रयोगः कदा भवति, किं सर्वेषां लकाराणां एकस्मिन्नेव काले प्रयोगः, आहोस्वित् भिन्ने भिन्ने काले प्रयोगः इति सर्वमपि अस्मिन् अध्याये वयं विस्तरेण जानीमहे। अतः शृण्वन्तु भवन्तः। अत्र क्रमेण दशानां लकाराणां विषये चर्चा क्रियते, अतः अत्र भवन्तः ध्यानेन शृण्वन्तु। अस्मिन् चतुर्थाध्याये सर्वेषां लकाराणां प्रयोगविषयः विस्तरेण चर्चितो वर्तते। कस्य लकारस्य कुत्र प्रयोगः इत्यादिकं भवन्तः एतस्मात् अध्यायात् ज्ञातुं प्रभविष्यन्ति इति। संस्कृतभाषायां 10 लकाराः सन्ति। 5 टित् लकाराः, 5 ङित् लकाराः। लट् लकारः वर्तमानकाले प्रयुज्यते। आङ्ग्लभाषायां प्रेजेंट टेन्स इति व्यवहारः दृश्यते। लिट् लकारः परोक्षभूतकाले प्रयुज्यते। आङ्ग्लभाषायाम् अस्य लकारस्य कृते परफेक्ट टेन्स इति व्यवहारः वर्तते। लुट् लकारः अनद्यतन भविष्यत्काले प्रयुज्यते। अस्य कृते आङ्ग्लभाषायां पेरिफेरेटिक फ्यूचर इति व्यवहारः वर्तते। लृट् लकारः सामान्य भविष्यत्काले व्याकरणे संस्कृतभाषायां प्रयुज्यते। तस्य कृते आङ्ग्लभाषायां सिंपल फ्यूचर टेन्स इति व्यवहारः दृश्यते। लोट् लकारः अस्य लकारस्य प्रयोगः आज्ञाद्यर्थे भवति। आङ्ग्लभाषायाम् इम्परेटिव मूड इति व्यवहारः। लङ् लकारस्तु अनद्यतन भूतकाले प्रयुज्यते। आङ्ग्लभाषायाम् अस्य लकारस्य कृते इम्परफेक्ट मूड इति व्यवहारः। लिङ् लकारस्तु विद्याद्यर्थे, तस्य कृते आङ्ग्लभाषायां पोटेन्शियल मूड इति व्यवहरन्ति। आशीर् लिङ् लकारः आशीरार्थे प्रयोगः भवति। अस्य कृते आङ्ग्लभाषायां बेनेडिक्टिव इति व्यवहरन्ति। लुङ् लकारः अस्य लकारस्य प्रयोगः सामान्यभूतकाले क्रियते। एतस्य लकारस्य कृते आङ्ग्लभाषायां ऑरेस्ट इति प्रयोगः वर्तते। लृङ् लकारः अस्य लकारस्य प्रयोगः संस्कृते क्रियातिपत्यर्थे क्रियते, अर्थात कंडीशनल मूड इति व्यवहरन्ति आङ्ग्लजनाः। एतेषां लकाराणां वाक्यनिर्माणकाले कथं प्रयोगो भवति इति क्रमेण जानीमः। तत्र आदौ लट् लकारविषये वयं जानीमः। भवन्तः स्मरन्तु, गते अध्याये एकस्य धातोः 10 लकारेषु अहं रूपाणि उक्तवान्। अतः तानि सर्वाणि रूपाणि अत्र भवन्तः स्मरन्तु, येन अत्र भवतां सौकर्यं भविष्यति। लट् लकारस्य प्रयोगः वर्तमानकाले भवति। तर्हि कः नाम वर्तमानकालः इति खलु जिज्ञासा आयाति। तर्हि तत्र ग्रन्थकारैः
प्रोक्तम् अस्ति प्रारब्धपरिसमाप्तिकत्वं वर्तमानत्वम्। अर्थात कस्याश्चित् क्रियायाः आरंभो दृश्यते किंतु समाप्तिः न दृश्यते, सा क्रिया वर्तमान कालबोधिका भवति। यथा उदाहरणमुखेन पश्यामः, चैत्रो गच्छति। अत्र वाक्ये चैत्रः गमन क्रियाम् आरब्धवान् किंतु अमुष्याः क्रियायाः समाप्तिः न जाता, अतः एषा क्रिया वर्तमान कालबोधिका क्रिया इति। एवमेव वहति जलमियं पिनष्टिगन्धानियम् इति मुद्राराक्षसे प्रयोगाः दृश्यन्ते। वर्तमानकालिकाः प्रयोगाः तावत् सर्वत्रापि काव्येषु गद्यकाव्येषु दृश्यन्ते। अत्र उदाहरणमुखेन प्रयोगद्वयं प्रदत्तमस्ति। भवन्तः इतोपि वर्तमानविषये बहून् प्रयोगान् ज्ञातुं प्रभवन्ति। तथा च शाकुन्तलेऽपि वर्तमानकालक्रियाबोधकं वाक्यम् एकं प्रस्तौमि। एताः तपस्विकन्यकाः इतः एव अभिवर्तते। अत्र अभिवर्तते इति परस्मैपदीरूपं वर्तमानकाले प्रयुक्तमस्ति। इत्यादीन्युदाहरणान्यपि वर्तमानकालबोधकानि इति। किन्तु प्रोफेसर् बेन् महोदयः कश्चिद् आङ्ग्लभाषायां व्याकरणं लिखितवान्, अर्थात् इंग्लिश ग्रामर् इति लिखितवान्। तस्मिन् पुस्तके सः वर्तमानकालविषये किञ्चित् स्वीयं विचारं प्रस्तौति। ते च विचाराः समीचीनाः, अतः अत्र अहं भवतां कृते किञ्चित् प्रस्तौमि। प्रोफेसर् बेन् महोदयः स्वीये हायर् इंग्लिश ग्रामर् इत्याख्ये ग्रन्थे वर्तमानकालविषयकं प्रत्याह वर्तमानकालस्य मुख्यतया प्रयोगः सार्वकालिकं सत्यं प्रकटयितुं भवति। अर्थात् वर्तमानकालः त्रिकालिकं शाश्वतं सत्यम् अभिव्यनक्ति। यथा सूर्यः प्रकाशते इति सर्वकालिकं सत्यमस्ति, द्विगुणितं द्वयं चतुष्टयं भवति इति शाश्वतं सत्यमस्ति। अतः वर्तमानकालः शाश्वतकालः इति वक्तुं युक्तम् इति बेन् महोदयानाम् आशयः। यतः कालोऽयं शाश्वतकालं बोधयन् वर्तमानार्थं बोधयति, तथा च वर्तमानकालः मुख्यतया अधोलिखितान् अर्थान् प्रकटयति। यथा विशेषक्रिया विशेषणैः प्रसंगादिभिश्च वर्तमानकालस्य बोधो भवति इति कथयति। अर्थात् विशेषक्रियाविशेषणैः अथवा प्रसंगादिभिश्च वर्तमानकालस्य बोधो भवति। यथा अधुना अहं गच्छामि, अत्र अधुना इति क्रियाविशेषणं पदं वर्तमानकालं बोधयति। सम्प्रत्यधीमहे इत्यादि, अत्र सम्प्रति इति पदं वर्तमानकालं बोधयति। एवमेव प्राकृतिकनियमान्, जीवितप्राणिनां स्वाभाविकगुणान्, विशेषताश्च स्थायिप्रबन्धान्, अन्यच्च स्थायिनः शाश्वतानि नियमितानि एकरूपाणि इत्यादीनि विषयाणि वर्तमानकालः प्रतिपादयति। यथा अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। अत्र अस्ति इति पदं सर्वकालिकं सत्यं शाश्वतं बोधयितुं सतसंगतिः कथय किं न करोति पुंसाम्, अन्यच्च नास्ति जीविताद् अन्यद् अभिमततरम् इह सर्वजन्तूनाम् इत्यादयः प्रयोगाः वर्तमानकाले अस्माभिः प्रयुज्यन्ते। कर्हिचित् समीपवर्ती भविष्यं बोधयितुमपि लट् लकारस्य प्रयोगो भवति। अर्थात् समीपवर्ती भविष्यत्कालं बोधयितुमपि लट् लकारस्य प्रयोगः भवति। तत्र भगवतः पाणिनेः सूत्रं प्रमाणमस्ति, वर्तमानसामीप्ये वर्तमानवद्वा इति सूत्रेण तथा भवति। इदानीम् उदाहरणं पश्यामः। कदा गमिष्यसि इति पृष्टे उत्तरम् आह एष गच्छामि अथवा एष गमिष्यामि इति। तर्हि कदा गमिष्यति इति भविष्यकालकं प्रश्नं वर्तमानक्रियया दीयते, एष गच्छामि। तर्हि वर्तमानसामीप्ये वर्तमानवद्वा इति सूत्रेण एतादृशः प्रयोगः कर्तुं शक्यते। अन्यत्र कुत्र लट्लकारस्य प्रयोगः भवति इति क्रमेण वयं पश्यामः। तात्कालिकम् अतीतं कार्यं बोधनार्थमपि
लट् लकारस्य प्रयोगः कर्तुं शक्यते। यथा कदा त्वं नगरात् आगतोऽसि, उत्तरम् आह अयम् आगच्छामि इति। उपाख्यानेषु भूतकालिकप्रसङ्गान् बोधयितुं लट् लकारस्य प्रयोगो भवति। यथा गृध्रो ब्रूते कस्त्वम्, अर्थात् गृधः पृष्टवान् कस्त्वम् इत्यर्थः। भूतकालिकमपि वर्तमानकालिकक्रियया प्रयोगः कर्तुं शक्यते। कदाचित् तु वर्तमानकालात् स्वभावम् अभ्यस्तकार्यं वा बोधनाय प्रयुज्यते। यथा पशुवधेनासौ जीवति, अत्र स्वभावं दर्शयति वर्तमानकालः। यदि कस्मिंचित् वाक्ये ननु इत्याकारक अव्ययस्य प्रयोगो भवति, कस्यचित् प्रश्नस्य उत्तरं च प्रदीयते, तदापि भूतकालस्य स्थाने लट् लकारस्य प्रयोगो भवति। तत्र च भगवतः पाणिनेः सूत्रं प्रमाणमस्ति, ननौ पृष्ठप्रतिवचने इति सूत्रं। यथा उदाहरणं परिशीलयन्तु। कटम् अकारशीः किम्, उत्तरम् आह ननु करोमि भोः। अत्र अकारशम् इति भूतकालिकक्रियास्थाने करोमि इति वर्तमानकालिकक्रिया प्रयुक्ता। अन्यत्र च यत्र च वाक्ये न नु वा अव्ययोः प्रयोगो भवति, तत्र विकल्पेन नान्योर्विभाषा इति सूत्रेण लट् लकारस्य प्रयोगो भवति। यथा कटम् अकारशीः किं न करोमि नकारशं वा नु करोमि न्वकारशं वा इत्येवं रीत्या प्रयोगाः अस्माभिः कर्तुं शक्यन्ते। प्रश्नवाचकानां किम् इत्यादि शब्दानां वाक्येषु प्रयोगे सति भविष्यदर्थे विकल्पेन लट् लकारः प्रयुज्यते। कश्चिद् विचारः इच्छा वा अभिप्रेता चेत् एव, अत्र मानं किं वर्ते लिप्सायाम् इति पाणिनेः सूत्रम्। इदानीम् उदाहरणं पश्यन्तु। किं करोमि करिष्यामि वा, क्वा गच्छामि गमिष्यामि वा, एतयोः कतरम् एतेषां कतमं वा भोजयसि भोजयिष्यसि भोजयितासि वा, एवं रीत्या लुट् लकारस्य लृट् लकारस्य एवं च वर्तमानकालस्य लट् लकारस्य च प्रयोगं कर्तुं प्रभवन्ति। यत्र अभीष्टार्थस्य सिद्धिर्भवति तत्र हेतुमतवाक्येषु भविष्यदर्थे लिप्स्यमानसिद्धौ च इति सूत्रेण लट् लकारः विकल्पेन विधीयते। यथा यः अन्नं ददाति दास्यति दाता वा, सः स्वर्गं याति यास्यति याता वा इत्यादि प्रयोगः कर्तुं शक्यते। यावत् तावत् तथा च एतदर्थ प्रतिपादकैः अन्यशब्दैः च सह भविष्यदर्थे विकल्पेन लट् लकारस्य प्रयोगो भवति। तत्र च यावत् पुरा निपातयोर्लट् इति पाणिनीयसूत्रं प्रमाणं। यथा यावत् स त्वं न पश्यति तावत् दूरम् अपसर इति। निश्चयार्थे यावत् पुरा इति निपातयोः प्रयोगे सति भविष्यदर्थे लट् लकारस्य प्रयोगो भवति। यथा यावत् यते साधयितुं तदर्थम् इति पुरा सप्तद्वीपां जयति वसुधाम् इति च प्रयोगः अस्माभिः एवं भूतः कर्तुं शक्यते। लटस्मे इति सूत्रेण स्म इति निपातेन सह लट् लकारस्य प्रयोगो भवति। तच्च भूतकालम् एव बोधयति। लट् लकारस्य प्रयोगः किन्तु भूतकालं बोधयति। यथा कस्मिंश्चित् वने भासुरको नाम सिंहः प्रतिवसति स्म क्रीणन्ति स्म प्राणमूल्यैर्यशांसि। अत्र भूतकालिकं व्यापारं बोधयितुं लट् लकारस्य प्रयोगः क्रियते। वाक्येषु अपि जातु इत्यनयोः निपातयोः प्रयोगे सति भूतकालार्थे अपि लट् लकारस्य प्रयोगो भवति। निन्दार्थः अभिप्रेतश्चेदेव तत्र गर्हायां लडपि जात्वोः इति सूत्रं प्रमाणं। यथा अपि जायां त्यजसि जातु गणिकाम् आधत्से जातु तत्र भवान् वृषलान् याजयति। एवं रीत्या लट् लकारस्य प्रयोगा भिन्नेषु भिन्नेषु स्थलेषु कर्तुं प्रभवन्ति भवन्तः। अधुना भूतकालं वयं पश्यामः। संस्कृतभाषायां भूतकालं बोधयितुं त्रयः लकाराः प्रयुज्यन्ते। ते च लिट् लकारः, लङ् लकारः, लुङ् लकारश्च। तर्हि लिट् लकारस्य प्रयोगविषयम् इदानीं पश्यामः।
परोक्षे लिट् इति सूत्रेण लिट् लकारस्य प्रयोगो भूत अनद्यतन परोक्षार्थे भवति। तर्हि परोक्षः कः इति चेत् उच्यते अत्र अतीतरात्रेः अन्त्ययामेन आगामिरात्रेः आद्ययामेन सहितो दिवसः अद्यतनः इति तद्भिन्नस्तु अनद्यतनः इति। परोक्षत्वं तु बहुप्रकारकैः निरूपितमस्ति। यथा वर्षशतवृत्तित्वम् इत्यपि केचन वदन्ति, वर्षसहस्रवृत्तित्वम् इति अन्ये कथयन्ति, द्वयवृत्तित्वं त्रयवृत्तित्वम् इति च अन्ये ब्रुवते। एवं रीत्या परोक्षविषये बहूनि मतानि सन्ति। एते पक्षाः भाष्ये अपि पतञ्जलिना प्रस्तुताः सन्ति। तत्र प्रयोक्तुः इन्द्रियागोचरत्वं परोक्षत्वम् इत्येव सर्वसम्मतम्। अर्थात् यः प्रयोक्ता भवति तस्य प्रयोक्तुः इन्द्रियागोचरत्वं यदस्ति तदेव परोक्षत्वम् इति तावत् सर्वेषां सम्मतमस्ति। यथा तां ताटकाक्षां निजघान रामः इति वयं प्रयोक्तुं शक्नुमः। निजघान इति घनधातोः लिट् लकारस्य प्रयोगः वयं न दृष्टवन्तः खलु, अतः प्रयोगं कर्तुं शक्नुमः। कृष्णः कंसं जघान, वयं न दृष्टवन्तः, वयं प्रयोक्तारः, अतः प्रयोक्तुः इन्द्रियागोचरोत्तमेव अस्ति इति कृत्वा लिट् लकारस्य प्रयोगः अत्र क्रियते। लिडुत्तम पुरुषप्रयोगस्तु यदा स्वव्यापारस्यापि वर्तमानता दशायां व्यासंगादीनां स्वयं अप्रतिसन्धाने ततः कार्येण अन्वितौ भवति। यथा बहुजगाद पुरस्तात् तस्य मत्ता किलाहम्। अर्थात स्वप्ने यद्भवद्भिः दृश्यते तस्य प्रतिपादनं यदा क्रियते तदानीं लिट् लकारे उत्तमपुरुषस्य प्रयोगः कर्तुं शक्यते। अधुना भूतकालिकः लङ्लकार प्रयोगविषयः चर्च्यते। यूज ऑफ इम्परफेक्ट इति आङ्ग्लपदम् अस्मिन्नर्थे वर्तते। अनद्यतने लङ् इति सूत्रेण लङ्लकारस्य प्रयोगः अनद्यतनभूतार्थे भवति। यथा तान् अभासत पौलस्त्यः। यदि वाक्येषु ह शश्वद् इति अव्ययो प्रयोगो भवति तदा लिङ्गर्थे लङ्लकारो विकल्पेन जायते। तत्र च हश्वतोर्लङ् च इति सूत्रं प्रमाणम्। यथा इति ह करोत् चकार वा शश्वद् अकरोत् चकार वा इति उदाहरणम्। इतोपि लङ्लकारस्य प्रयोगः कुत्र कुत्र कर्तुं शक्यते इति क्रमेण उच्यते। प्रश्ने चासन्नकाले इति सूत्रेण समीपवर्ती भूतकालसम्बन्धी कश्चित् प्रश्नः क्रियते तदा लिङ्गस्थाने विकल्पेन लङ्लकारः प्रयोक्तुं शक्यते। यथा अगच्छत् किं सः ग्रामं, किन्तु यदा दूरवर्ती भूतकालस्य अभिप्रायः तदा तु केवलं लिट् लकारस्य एव प्रयोगो भवति। यथा कंसं जघान किम्। यत्र लोट् लकारार्थे मा स्म इति निपाताभ्यां सह लङ्लकारस्य प्रयोगो भवति तत्र तिङन्तरूपे अडागमो न भवति। यथा मा स्म भवः, मा स्म करोत्, मा स्म प्ररुदितं युवाम् इत्यादयः प्रयोगः। लुङ् लकार प्रयोग विषयः। यूज ऑफ ऑरिस्ट। लुङ् इति सूत्रेण भूत सामान्यार्थे अर्थात अद्यतने अनद्यतने वार्थे लुङ् लकारस्य प्रयोगो भवति। यथा भट्टिकाव्ये कश्चित् श्लोकः वर्तते। सोऽध्यैष्ट वेदांस्त्रिदशानयष्ट पितॄन् पारित समांसस्तबन्धून् व्यजेष्ट षड्वर्गम् अरंस्तनीतौ समूलघातं न्यवधीदरीश्च इति। वस्तुतस्तु अतीतरात्रे अन्त्ययामेन आगामिरात्रे आद्ययामेन सहितो दिवसः अद्यतनः। अत्र जातमेव कार्यं लुङ् लकारेण बोध्यते। अर्थात अद्य यद् कार्यं जातं तत् कार्यं बोधयितुम् एव लुङ् लकारस्य प्रयोगः क्रियते इति केषाञ्चित् मतं। यतोहि अनद्यतने अर्थेस्तु लङ् लकारः वर्तते एव, अतः केषाञ्चित् अयम् अभिप्रायः वर्तते। परं सूत्राद् तादृशार्थः न प्रतीयते। यथा अद्य वृष्टिः अभूत् इति। यत्र क्रियायाः निरन्तरता समयस्य समीपता चोच्यते तत्र लुङ् लकारः प्रयुज्यते। यथा यावज्जीवम् अन्नम् अदात् येयं पौर्णमास्यातिक्रान्ता तस्याम् अग्निनाधित सोमेनायष्टा इति।
पुरे लुङ् चास्मे इति सूत्रेण पुरा शब्द प्रयोगे सति भूतानद्यतने विकल्पेन लुङ् लङ् लिट् लट् च प्रयोक्तुं शक्यते। यदि स्म शब्दस्य प्रयोगो नास्ति तदैव यथा वसन्तीः पुरा छात्राः अवात्सुः अवसन् ऊषुर्वा इति चतुर्णां लकाराणां प्रयोगः कर्तुं शक्यते। यजति स्म पुरा इत्यपि निषेधार्थक माङ्गयोगे मास्मयोगे च लुङ्लकारस्य प्रयोगो भवति। तिङन्तरूपे अडागमश्च न भवति। लोट्लकारार्थं च बोधयति। यथा इति ते संशयो मा भूत् मास्म प्रतीपं गमः इत्यादयः प्रयोगाः। एवं रीत्या भूतकालार्थे त्रयाणां लकाराणां प्रयोगाः भवन्तः कर्तुं शक्यन्ते। अधुना भविष्यत्कालः प्रोच्यते, फ्यूचर टेन्स इति। भविष्यत्कालं बोधयितुं लुट् लकारस्य लृट् लकारश्च प्रयोगः क्रियते। अनद्यतने लुट् इति सूत्रेण भविष्यति अनद्यतने अर्थे लुट् लकारस्य प्रयोगो भवति। लृट् शेषे च इत्यनेन सूत्रेण तु भविष्यत् सामान्ये अर्थे लृट् लकारस्य प्रयोगः इति। एतयोः लकारयोः इयान् विशेषो वर्तते। लुट् लकारो अद्य भिन्नं भविष्यदर्थं निश्चितरूपेण बोधयति। लृट् लकारस्तु भविष्यत् सामान्यार्थम् अनिश्चितरूपेण बोधयति। किंच लृट् लकारा समीपस्थकालं सतद भविष्यत्कालं च प्रकटयितुं प्रयुज्यते। यथा भट्टीमहाकाव्ये अयोध्यायां श्वः प्रयातासि कपे भरतपालिताम् आनन्दितारस्त्वां दृष्ट्वा प्रष्टारश्चावयो शिवं मातरः स मैथिल्या तोष्टा च भरतः परमः इत्यादयः भविष्यत्कालसम्बन्धिनः प्रयोगाः सन्ति। लुट् लकारस्य निषेधस्थलानि कानि सन्ति इति पश्यामः। नानद्यतनवत् क्रियाप्रबन्धसामीप्ययोः इति पाणिनिसूत्रेण यदि कार्यस्य निरन्तरता समयस्य समीपता च उच्यते तदा लुट् लकारस्य प्रयोगो न भवति। यथा यावत् जीवम् अन्नं दास्यति, अत्र दास्यति इत्यस्य स्थाने दाता इति लुट् लकारस्य प्रयोगो न कर्तुं शक्यते। या इयम् अमावस्या आगामिनी तस्याम् अग्नीन् आधास्यते सोमेन च यक्षते, अत्रापि आधास्यते इत्यस्य स्थाने आधाता यक्षते इत्यस्य स्थाने यष्टा च न प्रयोक्तुं शक्यते उक्त सूत्र निषेधात्। यत्र वाक्येषु अवरशब्दस्य प्रयोगो भवति समयस्य स्थानस्य वा काचित् सीमा च प्रोच्यते तत्रापि लुट् लकारो न प्रयुज्यते इत्यर्थबोधकं सूत्रं भविष्यत् मर्यादा वचने अवरस्मिन् इति पाणिनीसूत्रम् अत्र प्रमाणम्। यथा यः अयम् अध्वा गन्तव्यः आपाटलिपुत्रात् तस्य यदवरं कौशाम्ब्याः तत्र सक्तून् पास्यामः, अत्र पातास्मः इति न प्रयोगः। या अयं संवत्सरः आगामी तस्य यदवरम् आग्रहायन्या तत्र युक्ता अध्येष्यामहे, अत्र अध्येतास्महे इति प्रयोगः न भवति। कालविभागे च अहोरात्राणां यदि वाक्येषु अहन शब्दस्य रात्र शब्दस्य वा प्रयोगो भवति तदा लुट् लकारस्य प्रयोगो भवति। यथा यो अयं मास आगामी तस्य यो अवरः पंचदश रात्रः तत्र अध्येतास्महे। परस्मिन् विभाषा इति सूत्रेण यदि वाक्येषु परशब्दस्य प्रयोगो भवति केनचित् कालविशेषशब्देन अनन्तरकालार्थम् अभिप्रेतो भवति तदा च लुट् लृट् लकारयोः प्रयोगः कर्तुं शक्यते। यथा यो अयं संवत्सर आगामी तस्य यत्परम् आग्रहायण्या तत्र अध्येष्यामहे अध्येतास्महे वा। लृट् लकारस्य प्रयोग विषयः अर्थात यूज ऑफ सिंपल फ्यूचर। वर्तमान सामीप्ये वर्तमान वद्वा यत्र वर्तमान कालस्य समीपवर्ती भविष्यदर्थः वक्तुम् अभिप्रेतो भवति तत्र लृट् लकारस्य लट् लकारस्य च प्रयोगः कर्तुं शक्यते। यथा कदा गमिष्यसि एष गच्छामि गमिष्यामि वा। आशंसायां भूतवच्च यदि हेतुमत वाक्येषु आशार्थो अपि भविष्यति तदा तत्र भविष्यदर्थे लुङ् लट् लृट् इत्येतेषां प्रयोगो भवति। यथा देवश्चेद् अवर्षीत् वर्षति वर्षिष्यति वा। धान्यम् अवाप्स्म वपामः वप्स्यामः वा इति। यदि नम्रतापूर्णादेशार्थः भविष्यति तदापि लृट् लकारः प्रयोक्तुं शक्यते। यथा पश्चात् शरं प्रति गमिष्यामि। क्षिप्रवचने लृट् शीघ्रार्थानां प्रयोगे आशार्थे लृट् लकारेण
भवति यथा वृष्टिश्चेद क्षिप्रम आशु त्वरितं वा यास्यति शीघ्रं वप्स्यामः। यदि स्मरणार्थकः धातुभिः सह यत् शब्दस्य प्रयोगः नास्ति तर्हि लङ्लकारार्थे लिट् लकारो जायते। यथा स्मरामि कृष्ण गोकुले वत्सयामः। असंभावना असहनशीलता च इत्यर्थ गम्यमाने प्रश्नरूपेण निन्दार्थ गम्यमाने सति विधिलिङ्लकारस्य स्थाने विकल्पेन लिट् लकारो भवति। तत्र च किं वृत्ते लिङ्लृटौ इति सूत्रं प्रमाणं। यथा न संभावयामि न मर्षये वा भवान् हरिं निन्देत् निन्दयिष्यति वा। कः कतरः कतमा वा हरिं निन्देत् निन्दयिष्यति वा। एवं रीत्या प्रयोगाः अस्य लिट् लकारस्य कर्तुं शक्यन्ते। इदानीं लोट् लकार प्रयोग विषयं चिन्तयामः, अर्थात् यूज ऑफ इम्परेटिव मोड। लोट् च इति सूत्रेण विध्यर्थे निमन्त्रण आज्ञार्थे आमन्त्रणार्थे अधीष्टार्थे संप्रश्नार्थे प्रार्थनार्थे लोट् लकारस्य प्रयोगो भवति। सामान्यतया लोके अस्य लकारस्य प्रयोगः तु आज्ञार्थे भवति। तर्हि विधीनाम् आदेशः प्रेरणं वा, निमन्त्रणं नाम नियोगकरणम्, आमन्त्रणं नाम कामाचारानुज्ञा, अधीष्टः सत्कारपूर्वको व्यापारः, संप्रश्नः इदं कार्यं न वेति विचार्य निर्धारणं संप्रश्नः, प्रार्थनानां याचनम्। विध्यर्थे लोट् लकारस्य प्रयोगः प्रेरणार्थे भवति, न च निमन्त्रणादीनामपि प्रेरणान्तर्भावात् पौनरुक्त्यमिति वाच्यं। भृत्यादेः निकृष्टस्य प्रवर्तनमेव अत्र प्रेरणं ग्राह्यमिति। तद्यथा उदाहरणं स्वामी भृत्यं वदति भवान् वस्त्रं क्षालयत्विति। निमन्त्रणार्थे लोट् लकारस्य प्रयोगो यथा आवश्यके श्राद्ध भोजनादौ दौहित्रादेः प्रवर्तनम्, अर्थात अवश्य कर्तव्येषु प्रेरणम् एव निमन्त्रणम् इत्युच्यते। श्राद्धादौ दौहित्रस्य आगमनम् अनिवार्यरूपेण भवति, अतः एतादृशे संदर्भे निमन्त्रणपदस्य प्रयोगो भवति। त्रीणि श्राद्धे पवित्राणि दौहित्रा कुतपस्तिलः इत्यादि वचनानि अत्र प्रमाणानि। आमन्त्रणार्थे लोट् लकारस्य प्रयोगः यथा भवान् इदं कार्यं करोतु इति। अत्र वाक्ये कार्यं कर्तुम् आवश्यकं न भवति, कर्तुः कामाचारो भवति। अधीष्टार्थे उदाहरणं यथा माणवकं भवान् अध्यापयतु, अत्र सत्कृत्य प्रवर्तनम् इत्यर्थः। संप्रश्नार्थे यथा किं भो व्याकरणं भवान् अधीताम् इति। प्रश्नार्थे उदाहरणं यथा भवान् अन्नं मे ददातु। लोट् लकारस्य मध्यम पुरुषस्य प्रयोगः आज्ञार्थे, प्रार्थनार्थे, परामर्श प्रदानार्थे, आशीर्वाद प्रदानार्थे च क्रियते। यथा गच्छ कुसुमपुरं परित्रायध्वं क्षमस्वापराधं शुश्रूषस्व गुरून् कुरु प्रिय सखी वृत्तिं सपत्नी जने इत्यादयः प्रयोगाः मध्यम पुरुषस्य भवन्ति। लोट् लकार प्रथम पुरुषस्य प्रयोगः प्रायः आशीर्वादार्थं प्रकटयति, कदाचित् विनम्रादेशार्थमपि। यथा विधत्तां सिद्धिं नो प्रकीर्णः पुष्पाणां हरिचरणयो अंजलिरयं परजन्यः कालवर्षी भवतु। एवं रीत्या लोट् लकारस्य प्रयोगाः कर्तुं शक्यन्ते। अधुना विधिलिङ्लकार प्रयोग विषयः, अर्थात यूज ऑफ पोटेंशियल मूड। विधिलिङ्लकारस्यापि यस्मिन्नर्थे लोट् लकारस्य प्रयोगः, विधिलिङ्लकारस्यापि प्रयोगः तस्मिन्नेव अर्थे भवति यस्मिन्नर्थे लोट् लकारस्य प्रयोगः। अतः एतयोः लकारयोः भेदः नास्ति, उभयोः लकारयोः प्रयोगस्तावत् समानेषु अर्थेषु भवति। अत्र इतोपि विधिलिङ्लकारस्य क्वा प्रयोगः इति विषये किंचिद उच्यते। लिंग चौर्ध मुहूर्तुके यदि वाक्येषु मुहूर्ताद् ऊर्ध्वम् इत्याकारक शब्दस्य प्रयोगो भवति तदा विधिलिङ्लकारस्य लोट् लकारस्य कृत्य प्रत्यान्तस्य तव्यच्च प्रयोगो भवति। यथा मुहूर्ताद् ऊर्ध्वं यजेत यजतां यष्टव्यं वा। अर्हे कृत्य त्रिचश्च योग्यार्थे विधिलिङ्लकारस्य कृत्प्रत्यान्तस्य तव्यत् त्रजन्तस्य च प्रयोगो भवति। यथा त्वं कन्यां वहेः, त्वं कन्यायाः वोढाः, त्वया कन्या वोढव्या वा इति। एवमेव कामप्रवेदने अकच्चिति यदि वाक्ये कच्चित् शब्दस्य प्रयोगाभावः आशेच्छा आशा इच्छा च अभिप्रेता तदा विधिलिङ्लकारः प्रयुज्यते। यथा कामो मे भुञ्जीत भवान् अन्यत्र कच्चित् जीवति। एवं रीत्या अस्य विधिलिङ्लकारस्य प्रयोगः भिन्नेषु अर्थेषु कर्तुं शक्यते। आशीर्लिङ्लकार प्रयोग विषयः, यूज ऑफ वेनेडेक्टिव मूड। आशीर्लिङ्लकारस्य प्रयोगः
आशीर्वादार्थे भवति। किंच वक्तुः कामनां व्यनक्ति। लकारोऽयं यथा चिरञ्जीव्यात् भवान् कृतार्थः भूयासम् इत्यादयः प्रयोगाः आशीर्लिङ् लकारस्य भवन्ति। अन्तिमे लृङ् लकार प्रयोग विषयः यूज ऑफ कंडीशनल मूड। हेतु हेतुमद्भावे लृङ् लकारस्य प्रयोगो भवति। अर्थात यत्र एका क्रिया अन्य क्रियया बिना अपूर्णतां प्राप्नोति, अर्थात यत्र कारणस्य असफलता निश्चिता भवति तत्रार्थे लृङ् भवति। लकारस्य अस्य प्रयोगा भूतकालिकं हेतुहेतुमद्भावं भविष्यत्कालिकं हेतुहेतुमद्भावं च प्रकटयितुं भवति। यथा सुवृष्टिश्चेद् अभविष्यत् तदा सुभिक्षम अभविष्यत् इति भूतकालिकः लृङ् लकारस्य प्रयोगः। भविष्यत् कालार्थे अस्य उदाहरणं यथा यदि भवान् साधु अपठिष्यत् तर्हि उत्तीर्णो अभविष्यत्। अत्रार्थे लिङ् निमित्ते लृङ् क्रियातिपत्तौ इति सूत्रं प्रमाणं। हेतु हेतुमद्भावादि लिङ् निमित्तं तत्र भविष्यत्यर्थे लृङ् स्यात् क्रियायाः अनिष्पत्तौ गम्यमानायाम् इत्यर्थकं पाणिनीयं सूत्रं च प्रमाणम्। एवं रीत्या एतेषां दशलकाराणां प्रयोगः भवन्तः कर्तुं शक्नुवन्ति। अस्मिन् अध्याये सर्वेषामपि लकाराणां प्रयोगविषयः विस्तरेण प्रतिपादितः वर्तते। लट् लकारस्य प्रयोगः कुत्र भवति? वर्तमाने भवति। लिट् लकारस्य प्रयोगः कुत्र भवति? परोक्षे भवति। एवं रीत्या सर्वेषामपि लकाराणां प्रयोगः प्रदर्शितः। भवन्तः अस्मिन् विषये जागरूकतया बारंबारं चित्तं ददतु, येन लट् लकार संबंधी विषयः भवतां बुद्धौ आगमिष्यति। तेन एतेषां सर्वेषामपि लकाराणां प्रयोगः भवन्तः साधुतया कर्तुं शक्नुवन्ति। किंच कदाचित् लट् लकारस्य प्रयोगः अन्यं कालम् अर्थात् वर्तमानकालात् भिन्नं कालमपि बोधयितुं प्रयुज्यते। एवं रीत्या अत्र अस्मिन् अध्याये चर्चा अस्माभिः विहिता। एवं च अयम् अध्यायः अत्रैव समाप्तिम् अवाप्नोति। धन्यवादः।